ॐ श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिर्हृदिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लकारार्थप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र आदौ तावत् किं वृत्ते लिप्सायाम् इत्येतस्य सूत्रस्य अर्थः दृष्टः। तत्रोक्तं किं वृत्तं विभक्त्यन्तम्। किं शब्दमादाय वृत्तम् अथवा किं शब्देन वृत्तं निष्पन्नं किं वृत्तं तत्र विभक्त्यन्तञ्च तदपेक्षितं। तादृशः किं वृत्तस्य प्रयोगे सति किं वृत्तस्य विभक्त्यन्तस्य प्रयोगे सति लिप्सार्थे गम्यमाने धातोः लट् वा स्यात् इति उक्तम्। अतः कङ्कतरं कथमं वा भोजयसि, कङ्कतरं कथमं वा भोजयिष्यसि, कङ्कतरं कथमं वा भोजयितासि इत्यादीनि उदाहरणानि सविकल्पम् अस्माभिः तत्र दृष्टानि। तदनन्तरं तत्र दलकृत्यं दृष्टं। लिप्सायां किं कः पाटलिपुत्रं गमिष्यति इति। ततः अग्रिमं सूत्रं पठितं। लिप्स्यमानसिद्धौ च तस्य अर्थः दृष्टः। लिप्स्यमानेन अन्नादीनां स्वर्गादेः सिद्धौ गम्यमानायां भविष्यति लड् वा स्यात् इति तत्र दृष्टं। ततः उदाहरणं दृष्टं। योन्नं ददाति दास्यति दाता वा सस्वर्गं यास्यति याता वा इति एकेनैव उदाहरणेन वाक्यत्रयात्मकम् अत्र इदम् उदाहरणं दृष्टम् एकेनैव वाक्येन। तदनन्तरं लोडर्थलक्षणे च इति अग्रे सूत्रम् अस्माभिः पठितम्। तत्र सूत्रस्य अर्थः दृष्टः। लोडर्थः प्रैषादिः लक्ष्यते येन तस्मिन् वर्तमानात् धातोः भविष्यति लड् वा स्यात् इति। कृष्णश्चेद्भुङ्क्ते त्वङ्गाश्चारया इति उदाहरणं तत्र दृष्टं। पक्षे लुट् लृटौ अपि भवतः, अतः कृष्णश्चेद्भोक्ता भोक्ष्यते वा त्वङ्गाश्चारया इत्यपि उदाहार्यम् इति व्याख्यायां दृष्टम्। तदनन्तरं लिङ्चोर्ध्वमौहूर्तिके इति अग्रिमं सूत्रं पठितम्। तत्र ऊर्ध्वं मुहूर्ताद्भवः ऊर्ध्वमौहूर्तिकः। यथा पूर्वस्यां शालायां भवः पौरुशालः इति तद्वत्, परन्तु प्रकृते तु निपातनात् समासः उत्तरपदवृद्धिश्च साधिता, यतः निमित्ताभावे तद्धितार्थोत्तरपदमाहारे च इत्यनेन समासः अत्र न भवति स्म। अतः सम्यक्। ततः सूत्रस्य अर्थः दृष्टः। ऊर्ध्वमौहूर्तिके भविष्यति लोडर्थलक्षणे वर्तमानात् धातोर्लिङ्लटौ वा स्तः मुहूर्तादुपरि उपाध्यायश्चेदागच्छेत् आगच्छति आगमिष्यति आगन्ता वा अथ त्वं छन्दोधीष्व इति उदाहरणम् अत्र दृष्टं। नाम एकेन वाक्येन उदाहरणान्तराणि अत्र दृष्टानि। लकारचतुष्टयोपेतानि उदाहरणानि। तदनन्तरं तत्र तृतीये पादे एव अन्यविधा काचित् लकारार्थव्यवस्था वक्तुम् आरब्धा ग्रन्थकारेण। तत्र सूत्रं पठितं। वर्तमानसामीप्ये वर्तमानवद्वा इति। सूत्रस्य अर्थः दृष्टः। समीपमेव सामीप्यं स्वार्थे श्यै इत्युक्तम्। वर्तमाने लट् इत्यारभ्य नाम सूत्रार्थः उक्तः। वर्तमाने लट् इत्यारभ्य उणादयो बहुलम् इति यावत् येनोपाधिना प्रत्ययाः उक्ताः
ते तथैव वर्तमानसमीपे भूते भविष्यति च वा स्युः इति अर्थः दृष्टः। कदा आगतोऽसि, अयमागच्छामि, अयमागमं, कदा गमिष्यसि, एष गच्छामि, गमिष्यामि वा इति तत्र उदाहरणानि दृष्टानि। ततः आशंसायां भूतवच्च इति सूत्रम् अस्माभिः आरब्धं गतपाठे। अत्र सूत्रस्य पदच्छेदः प्रकृते किं किम् अनुवर्तते तद् किञ्च का नाम आशंसा इति अस्माभिः पठितम्। अप्राप्तस्य प्रियस्य प्राप्तीच्छा आशंसा भवति इति तत्र व्याख्यायाम् अस्माभिः ज्ञातम्। अस्य सूत्रस्य अर्थस्तु द्रष्टव्यः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। आगममिति वर्तमानवत्वाभावे भूते लुङ् कदा गमिष्यसीति गमनात् प्राक् प्रश्ने एष गच्छामि इत्युत्तरम् अव्यवहितोत्तरकाले गमिष्यामि इत्यर्थः। एष इति तु अयमिति पदव्याख्येयः वर्तमानकालसमीपे भविष्यति लट्, गमिष्यामि वेति वर्तमानवत्वाभावे भविष्यति लृट्, आशंसायां भूतवच्च नानुवर्तते इति अत्र व्याख्यानमेव शरणम्। अप्राप्तस्य प्रियस्य प्राप्तीच्छा आशंसा सा च भविष्यद्विषयैव भूते इच्छाविरहात् तदाह भविष्यति काले इति। एवम् एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयं तृतीयः पाठः अस्माकं क्रमे। अस्य लकारार्थप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे लकारार्थप्रकरणस्यास्य चतुर्थः पाठः आरब्धो भवति। तत्र चतुर्थे अस्मिन् पाठे आशंसायां भूतवच्च इत्येतस्य सूत्रस्य अर्थः अस्माभिः द्रष्टव्यो वर्तते। व्याख्याता इङ्गितं करोति भविष्यति काले इति मूले पश्यामः। भविष्यति काले भूतवद् वर्तमानवच्च प्रत्ययाः वा स्युः आशंसायाम्। आशंसार्थः यदि अस्ति तर्हि भविष्यति काले भूतवत् प्रत्ययाः अपि भवन्ति, वर्तमानवत् प्रत्ययाः अपि भवन्ति, विकल्पेन भवन्ति। तर्हि पक्षे भविष्यत्काले ये प्रत्ययाः विहिताः वर्तन्ते तेपि भवन्ति इति भावः। एवं खलु। उदाहरणं पश्यामः। व्याख्याता इङ्गितं करोति देवश्चेदिति। मूले पश्यामश्चेत् उदाहरणं समग्रं देवश्चेद् अवर्षीत्। वर्षति वर्षिष्यते वा, धनम् अवाप्स्म, वपामो वप्स्यामो वा। एवं खलु। पश्यन्तु व्याख्याता कथयति देवः पर्जन्यः। देवः नाम कः? पर्जन्यः। अत्र आशंसा अस्ति। कस्य? धान्यस्य आशंसा वर्तते, प्राप्ति इच्छा वर्तते। सम्यक् व्याख्याता कथयति देवः पर्जन्यः अवर्षीत् चेत् धान्यम् अवाप्स्म, वर्षति चेत् वपामः, वर्षिष्यति चेत् वप्स्यामः इत्यन्वयः। एवं खलु। अग्रे तत्र पाठः किञ्चित् नष्टः वर्तते। भूतवद्भावात् भविष्यति लुङ्, अवर्षीत् अवाप्स्म च भवति इति भावः। भूतवद्भावात् सत्यं भूतवद्भावः अत्र जातः वर्तते खलु इति कारणात्। अत्र मम टीकायां भू इति लुप्तं वर्तते, अतः तद् योजयन्तु कृपया।
इत्यन्वयः एतदनन्तरं पूर्णविरामश्च तत्र स्थापनीयः। अतः भूतवद्भावात् भूतवद्भावकारणात् भविष्यतः अर्थे लुङ् भवति। कः लुङ् अस्ति? देवश्चेत् अवर्षीत्, अवर्षीत् इति लुङ् अस्ति। अवाप्स्म धान्यम्, अवाप्स्म इति अपि लुङ् वर्तते। वप् धातोः एवं खलु कथयति, तदेव कथने अस्ति व्याख्यातः। वप् धातोः लुङि उत्तमपुरुषबहुवचने अवाप्स्म इति भवति, एवं खलु। अग्रे कथयति, वृष्टिवापयोः उभयोः अपि आशंसाविषयत्वात् उभयत्रापि लुङ्। आमामामां, वृष्टिविषयिणी अपि आशंसा प्रकृते वर्तते, वापविषयिणी अपि आशंसा प्रकृते वर्तते, एवं खलु। अतः उभयत्रापि लुङ् भवति इति। सम्यक्। वर्तमानवत्वपक्षे तु लट्। अतः उक्तं, किमुक्तं मूले पश्यन्तु, देवश्चेत् वर्षति इत्यपि अस्ति खलु। कथयति, तदुभयाभावे तु लृट्, देवश्चेद् वर्षिष्यति वप्स्यामो वा। लटः पक्षे देवश्चेद् वर्षति वपामो वा, देवश्चेद् वर्षिष्यति वप्स्यामो वा। सर्वत्र अर्थः भविष्यत एव, परन्तु लकारभेदः। लुङपि भवति, अपि च लृट्, लुङपि भवति, लट् अपि भवति, लृडपि भवति इति भावः। सम्यक् इत्युक्तम्। इति तु उदाहरणानि। अग्रे कश्चन विशेष उच्यमानः अस्ति, तं विशेषं पश्यामः। ननु भूतवत्वपक्षे लङ्लिटावपि कुतो न स्याताम्। भूतवद्भावः कृतः, तर्हि लुङेव कुतः? लङपि भवतु, लङपि भूतसम्बद्धः एव खलु, लिडपि भवतु, लिडपि भूतसम्बद्धः एव खलु, कुतो न स्यात् इत्यतः सामान्यातिदेशे इति। मूले पश्यन्तु, सामान्यातिदेशे विशेषानतिदेशात् इति व्याख्याता कथयति, भूतवत् सामान्ये विहितस्य अतिदेशात् अद्यतनभूतत्वविशेषविहितयोः, विशेषात् अनद्यतनभूतत्वविशेषविहितयोः लङ्लिटोर्नातिदेश इत्यर्थः। सामान्यातिदेशे विशेषानतिदेशः इति न्यायः एव वर्तते। सामान्यातिदेशे सति विशेषस्य अतिदेशः न भवति। अत्र भूतवद्भावः सामान्येन उक्तः। सामान्येन भूते लुङ् विहितः वर्तते। लङ् लिट् अथवा लिट् लङ् तु विशेषतः भूते विहितः वर्तते। अनद्यतनकाले एव तादृशः लिट् विहितः वर्तते। सः लिट् अपि च लिट् परोक्षे अनद्यतने च लङ् विहितः वर्तते। अतः तयोः विशेषभूतार्थे विधानं वर्तते, सामान्यभूतार्थे विधानं न वर्तते इति कृत्वा प्रकृते लुङेव सामान्यतया विधीयते। सामान्यातिदेशः प्रकृते कृतः वर्तते इति कृत्वा। अतः विशेषस्य तु अनतिदेशः, नाम अतिदेशः न भवति इति भावः। एतच्च भाष्ये स्पष्टं, नाम भाष्ये इदं स्पष्टीक्रियते भोः। अतः प्रकृते लुङेव भवति, लङ्लिटौ न शङ्कनीयौ इति भावः। समीचीनम्। ततः अग्रिमं सूत्रम् अधुना अत्र पठामः। अग्रे सूत्रं वर्तते, क्षिप्रवचने लृट् इत्यस्ति। तत्र क्षिप्रवचने इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। लृट् इति प्रथमान्तं भवति। क्षिप्रस्य वचनं क्षिप्रवचनं, तस्मिन् क्षिप्रवचने एवं विग्रहः
द्रष्टुं शक्यः। प्रकृतसूत्रं प्रति आशंसायां भूतवच्च आशंसायाम् इत्यनुवर्तते, भविष्यदिगम्यादयः इत्यतः भविष्यति इति अनुवर्तते, धातोः प्रत्ययः परः परश्च इत्यादिकं लभ्यते। व्याख्याता कथयति वचनग्रहणात् क्षिप्रपर्याये इति लभ्यते। क्षिप्रशब्दयोगे एव लृट् यदि तर्हि तु क्षिप्रे लृट् इत्येव सूत्रं कथयति स्म। वचनशब्दस्य गौरवं कुतः इति चेत् तेन क्षिप्रपर्यायः नाम क्षिप्रार्थे अन्येपि ये शब्दाः भवन्ति तेषु उपपदेषु सत्सु अपि लृट् भवति इति भावः आशंसायां गम्यमानायाम्। अतः कथयति व्याख्याता तदाह क्षिप्रपर्याये इति। मूले उक्तं खलु क्षिप्रपर्याये उपपदे पूर्वविषये लृट् स्यात् इति। पूर्वविषये नाम आशंसाविषये। तद् व्याख्याता कथयन्नपि अस्ति पूर्वविषये आशंसायाम् इत्यर्थः। आशंसायां भूतवच्च इत्यस्यापवादः। आशंसायां भूतवच्च इत्यस्य अपवादः वर्तते, यतः अत्र क्षिप्रार्थः अतिरिक्तः वर्तते इति भावः। एवं खलु उदाह्रियते किं वृष्टिश्चेत् क्षिप्रमाशु त्वरितं वा यास्यति। शीघ्रं वप्स्यामः। शीघ्र इत्यत्र मम पुस्तके अनुस्वारः लुप्तः वर्तते मूले। भवतामपि यदि तथा अस्ति योजयन्तु, अनुसारं स्थापयन्तु। एवं खलु वृष्टिश्चेत् क्षिप्रं नाम शीघ्रम्, आशु नाम शीघ्रं, त्वरितं नाम शीघ्रम् इत्येव अर्थः। शीघ्रं क्षिप्रं त्वरितं वा यास्यति, शीघ्रं वप्स्यामः। झटित्येव वयं वपनं करिष्यामः, बीजवपनं करिष्यामः इति भावः। तर्हि प्रकृते आशंसायां लृट् विहितः। क्षिप्रवचनार्थे क्षिप्रवचने उपपदे सति इति भावः। सम्यक्। अग्रे कथयति व्याख्याता ननु क्षिप्रवचने न इत्येतावतैव आशंसायां क्षिप्रपर्याये उपपदे भविष्यति न भूतवत् न वर्तमानवत् इति लाभात् लृट् ग्रहणम् अनर्थकम्। भविष्यति गम्यादयः इत्यतः भविष्यति अनुवर्तते एव खलु। अतः भविष्यति लृट् तत्र क्षिप्रवचने लृट् इति वक्तव्यस्य अपेक्षा अस्ति। क्षिप्रवचने न इति निषेध एव उच्यताम् वा न वा। तेनैव भूतवद्भावस्य वर्तमानवद्भावस्य च निवृत्तिः भविष्यति। भविष्यदर्थे यः लकारः सः अत्र उपस्थितः भविष्यति। तर्हि किमर्थं लृट् ग्रहणं, लृट् ग्रहणं कुतः इति चेत् तदुच्यते नेति वक्तव्ये इति। मूले पश्यन्तु नेति वक्तव्ये नाम क्षिप्रवचने न इति वक्तव्ये लृट् ग्रहणं लुटोपि विषये यथा स्यात्। व्याख्याता कथयति क्षिप्रवचने न इत्युक्ते सामान्यादिदेशे विशेषानिर्देशः इति न्यायेन भविष्यत् सामान्ये विहितस्य लृटः एव निषेधः स्यात् न तु लुटः। तस्य अनद्यतनभविष्यद्विशेषविधानात् लृट् ग्रहणे तु उक्तविषये लृडेव स्यात् न तु लकारान्तरम् इति लाभात् लुटोपि विषये लृडेव लभ्यते इति अर्थः। लुटः विषये अपि लृट् एव भवतु इत्येतदर्थं विशेषेण प्रकृते लृट् ग्रहणं कृतं वर्तते इति भावः। श्वः शीघ्रं वप्स्यामः। पश्यन्तु व्याख्याता कथयति अनद्यतनत्वद्योतनाय श्वशब्दः उपात्तः नाम श्वः इति अव्ययमत्र उक्तम् इति भावः। अत्र न लुड् इति भावः प्रकृते लुट् न भवति इति भावः इति अर्थः। अपि तु अनद्यतनभविष्यदर्थः अस्ति चेदपि लृडेव भवति इति भावः। एतदर्थं लृट् ग्रहणं सूत्रे कृतं वर्तते इत्यर्थः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयं
अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं भवति आशंसावचने लिङ् इत्यस्ति। तत्र आशंसावचने इति सप्तमी विभक्तेः एकवचनान्तं भवति, लिङ् इति प्रथमान्तं भवति, एवं खलु। तत्र आशंसा उच्यते अनेन इति आशंसावचनं। तस्मिन् आशंसावचने इति विग्रहः ज्ञातुं शक्यः, उपपदसमासपरकः। व्याख्याता कथयति आशंसायाः प्राप्तीच्छायाः भूते असम्भवात् भविष्यतीति लभ्यते इति मत्वा आह भविष्यतीति। एवं खलु। गतसूत्रे क्षिप्रवचने लृट् इत्यत्र भविष्यति इत्यस्य अनुवर्तनं मया उक्तं क्वचित्, तथा नास्ति। सः अर्थः वस्तु वर्तमानसामीप्ये वर्तमानवद्वा इत्यतः आरब्धः वर्तते। भविष्यति इति तस्य अनुवर्तनमत्र न भवति, यतः समीपस्थः कालः भविष्यदपि भवति, भूतः अपि भवति, एवमेव। अतः तत् परिष्कुर्वन्तु। अत एव आशंसायां भूतवच्च इत्यत्र किमुक्तं, वर्तमानसामीप्ये इति नानुवर्तते, वर्तमानवत् इति यदि वर्तमानसामीप्ये इति यदि नानुवर्तते तत्र क्व आशंसायां सत्यं प्राप्तीच्छा भविष्यद्विषया, अतः भविष्यदर्थः लभ्यते। सम्यक् सा च आशंसा क्षिप्रवचने इत्यत्रापि सम्बध्यते, क्षिप्रवचने लृट् इत्यत्रापि सम्बध्यते, आशंसावचने लिङ् इत्यत्रापि आशंसाविषयः अस्ति, अतः भविष्यदर्थः अत्रापि उत्पन्नः भवति आशंसायाः भविष्यत् विषयत्वात्। सम्यक्। अतः भविष्यति इति अनुवर्तनेन लभ्यते इति यद् मया उक्तं तत् कृपया परिष्कुर्वन्तु इति प्रार्थये। अस्तु किं कथयति व्याख्याता अधुना पश्यामः। प्राप्तीच्छायाः भूते असम्भवात्, नाम भूते न भवति इति कृत्वा भविष्यतीति लभ्यते, भविष्यतीति पदम् अत्र लभ्यते इति मत्वा आह भविष्यतीति मूले सूत्रार्थः द्रष्टव्यः। आशंसावाचिनि उपपदे भविष्यति लिङ् स्यात्, न तु भूतवत्। व्याख्याता कथयति न तु भूतवदिति कथयति। आशंसायां भूतवच्च इत्यस्यापवादः तदाह न तु भूतवत् आशंसायां भूतवच्च इति खलु पठितं, तस्य अयम् अपवादः वर्तते। अत्र आशंसावचने लिङ् भवति। तत्र आशंसार्थः, आशंसा इति उक्तं तावदेव, अत्र तु आशंसापरकं वचनम् अपेक्षितं भवति। आशंसा इति साक्षात् अत्र प्रयुक्तं भवेत् इति भावः, तद् उदाहरणे स्फुटीभविष्यति। अतः आशंसायां भूतवच्च प्रकृतसूत्रे च अयमेव भेदः। तत्र तु प्रकरणादिना आशंसा गम्यमाना भवति चेत् पर्याप्तं, प्रकृते तु आशंसावचनं साक्षात् अपेक्षितं, तथा चेत् लिङ् भवति इति भावः, भूतवत्तु न भवति इति भावः। अस्तु, उदाहरणं पश्यामः। व्याख्याता उदाहरणं प्रति इङ्गितं करोति। गुरुश्चेदिति मूले पश्यामश्चेत् तत्र उच्यते गुरुश्चेद् उपेयात् आशंसे अधीय। एवं खलु व्याख्याता गुरुश्चेद् गुरुरुपेयात् चेत् क्षिप्रम् अधीय इत्याशंसे इत्यन्वयः। क्षिप्रवचने लृट् इत्यतः क्षिप्रमिति सम्बध्यते वा? आशंसावाचिनि भविष्यति लिङ् स्यात्, न तु भूतवत्। अतः क्षिप्रम् इति सम्बध्यते वा इति व्याख्यातुः एतया पङ्क्त्या ज्ञायमानमस्ति।
वस्तुतः अर्थः गुरुश्चेत् आगच्छ, गुरुश्चेत् उपेयात्, आशंसे अधीय। नाम गुरुः यदि आगच्छेत् तर्हि अहं पठेयम् इति भावः, अध्ययनं कुर्याम् इति भावः। प्रकृते आशंसा विषयः गम्यमानः वर्तते, प्राप्तीच्छा अत्र वर्तते अध्ययनविशेषस्य गुरोः आगमनस्य वा इति। एवं खलु। अग्रे तत्र मूले आशंसे क्षिप्रम् अधीय व्याख्याते क्षिप्रप्रयोगेऽपि परत्वात् लिङेव न तु लृडिति भावः। केन क्षिप्रवचने लृडिति लिट् न भवति, परन्तु लृट् एव भवति इति उदाहरणान्तरेण अत्र ज्ञातव्यं। क्व आशंसे क्षिप्रमधीय, कुतः आशंसावचनप्रयोगः अत्र वर्तते। क्षिप्रवचने लृड् इति इत्येतस्य उदाहरणे तु आशंसावचनप्रयोगः नास्ति, क्षिप्रवचनप्रयोगस्तु अस्ति, परन्तु आशंसावचनप्रयोगः तत्र नास्ति। अयमेव भेदः वर्तते। अतः प्रकृते लिङेव भवति। अधीय इति लिङे उत्तमपुरुषस्य एकवचनं वर्तते। गुरुश्चेत् उपेयात् इत्यपि लिङः उत्तमपुरुषस्य एकवचनस्य इदं क्रियापदं भवति। उपपुसर्गपूर्वक इण गतौ इति धातोः इदम् अस्ति क्रियापदम् उपेयात्, प्रथमपुरुषस्य एकवचनमिदम्। अधीय इति तु उत्तमपुरुषस्य एकवचनमस्ति। तत्सर्वमपि अस्माभिः पूर्वं पठितं वर्तते दशगण्या। सम्यक् इति उदाहरणद्वयोपेतस्य आशंसावचने लिङ् इत्येतस्य विशेषः भवति। उदाहरणद्वयं किं? गुरुश्चेत् उपेयात्, आशंसे अधीय इति एकम्, आशंसे क्षिप्रमधीय इति च अपरम्। उदाहरणद्वयेपि आशंसावचनरूपम् उपपदम् अस्ति आशंसे इति। आङ् उपसर्गपूर्वक शंसधातोः इदं क्रियापदं भवति। सम्यक्। एतेन च आशंसा गम्यमाना अस्ति इति भावः। अस्तु, इदानीम् अग्रिमसूत्रम् अस्माभिः अत्र पठनीयं वर्तते। व्याख्याता इङ्गितं करोति सूत्रं प्रति, नानद्यतनवत् इत्युक्तवान्। मूले सूत्रं पश्यामश्चेत् सूत्रमस्ति नानद्यतनवत्क्रिया प्रबन्धसामीप्ययोः इत्यस्ति। निषेधः अस्ति अयं। न इति अव्ययपदं भवति। अनद्यतनवत् इति द्वितीयं पदम् इत्यपि अव्ययपदमेव वर्तते। वतिप्रत्ययान्तं क्रिया प्रबन्धसामीप्ययोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। आहत्य न अद्यतनवत् क्रियाप्रबन्धसामीप्ययोः इति त्रीणि अत्र पदानि भवन्ति। सम्यक्। धातोः प्रत्ययः परश्च इत्यादिकम् अत्र अनुवर्तते। अग्रे कथयति किं कथयति चेत् क्रियायाः प्रबन्धः सातत्यं। सामीप्यं तु पूर्वं पठितमेव अस्ति अस्माभिः। क्रियाप्रबन्धः नाम कः? सातत्यम्, अनवरतता, सततता अथवा सातत्यं। तदाह क्रिया सातत्ये इति। एवं खलु। व्याख्याता अग्रे कथयति अनद्यतनवत् इत्यनेन अद्यतनभूते भविष्यति च विहितौ लङ्लुटौ विवक्षितौ। अनद्यतनभूते
भूते लङ् विहितः अनद्यतने भविष्यति लुट् विहितः तौ अत्र अनद्यतनशब्देन विवक्षितौ स्तः। तदाह लुङ् लुटौ न इति सूत्रार्थः द्रष्टव्यः। मूले क्रियायाः सातत्ये एवं खलु सामीप्ये च गम्ये लङ् लुटौ न स्तः लङ् लुटौ न भवतः इति भावः। उदाहरणे इतोपि स्फुटी भविष्यति। अग्रे कथयति अनद्यतने भूते लङ् न भवति। भविष्यति अनद्यतने च लुट् न इत्यर्थः। क्रियायाः सात्वित्य सामीप्ये च गम्ये लङ् लुटौ न भवतः। तत्र अनद्यतनं भूतः चेत् लङ् न भविष्यति, अनद्यतनः भविष्यत् चेत् लुट् न भविष्यति इति सूत्रस्य अर्थः। एवं खलु अन्यः कश्चन लकारः भूतार्थे अस्ति सः भविष्यति, अन्यः कश्चन लकारः लुड्वर्जं सः भविष्यति भविष्यतः अर्थे भविष्यति। सम्यक् कथयति क्रियासातत्ये लङ् निषेधमुदाहरति। लङः निषेधः प्रकृते क्रियासातत्यार्थे उदाह्रियमाणः वर्तते। किं यावज्जीवम् अन्नम् अदात् इति। यद्यपि मूले एकेन वाक्येन उभयमपि उदाहृतं वर्तते। यावज्जीवम् अन्नम् अदात् दास्यति वा कथयति तत्र अदात् इति लुङः प्रयोगः वर्तते। प्रक्रिया पूर्वं पठिता अस्ति तथापि व्याख्याता स्मारयन् अस्ति। कथयति लुङि गातिस्था इति स्विचो लुक्। एवं खलु सामीप्ये उदाहरिष्यन्नाः सामीप्यमिति। येयमिति तद् अग्रे तर्हि व्याख्यातः तु लुङः एव चर्चा कृता प्रथमे उदाहरणे। लृडपि अस्ति खलु तत्र यावज्जीवम् अन्नम् अदात् दास्यति वा। यावज्जीवम् अन्नम् अदात् नाम एतावत् पर्यन्तं यावज्जीवं नाम समग्रे अपि जीवने यावज्जीवमिति अग्रे पठिष्यते। रणमुलन्तः प्रयोगः अस्ति कृदन्तेषु पठिष्यते। यावद्विन्दजीवयोः इत्यत्र पठिष्यते। एवं खलु यावत् पर्यन्तं जीवनं कृतवान् तावत् पर्यन्तम् अन्नम् अदात् दत्तवान् इति भावः। क्रियायाः सातत्यम् अस्ति। अथवा यावत्पर्यन्तं जीवनं करिष्ये तावत्पर्यन्तम् अन्नं दास्यति अनवरतं दास्यति इति भावः। अपि च प्रकृते अनद्यतनविषये सत्त्वे अपि लङ् वा लृट् वा न जातः इति भावः। एवं खलु अग्रे कथयति सामीप्यमिति। मूले पश्यन्तु सामीप्यं तुल्यजातीयेन अव्यवधानम्। येन सामीप्यं प्रति कथयन् अस्ति। सामीप्ये उदाहरन् अस्ति। सामीप्ये निषेधः उच्यमानः अस्ति। कस्य अनद्यतन अर्थे विहितस्य लकारस्य नाम लङः लुडो वा। एवं खलु तत्र सामीप्यम् आदौ सामीप्यविषये विशेषं कथयन् अस्ति येन अग्रे उच्यमानानाम् उदाहरणानां स्पष्टता स्यात्। सम्यक् किं कथयति येयमिति। येयं पौर्णमास्यतिक्रान्ता तस्याम् अग्नि आधिता। तस्याम् अग्नि आधिता।
इदानीम् इतः पूर्वम् एतत् सम्यक्तया अवधारणीयं, नाम सामीप्यं जातीयेन अव्यवधानं। नाम केनचन सजातीयेन अथवा समानजातीयेन व्यवधानं यदि न कृतं भवति तर्हि सामीप्यमेव अङ्गीक्रियते। यदि समानजातीयेन व्यवधानं कृतं भवति तदा तु सामीप्यं नश्यति इति भावः खलु। व्याख्याता कथयति, न उदाहरणं पश्यामः। येयं पौर्णमासी अतिक्रान्ता तस्याम् अग्निना आधिता। अग्निना इति तृतीया विभक्तेः एकवचनान्तं वर्तते। अग्निना आधिता, सोमेन अयष्टा, उभयत्रापि लुङ् अस्ति। व्याख्याता कथयति, पौर्णमास्याः उपरि कृष्णपक्षे कतिपय अहोरात्रैः व्यवधाने अपि सामीप्यम् अस्ति एव। येयं पौर्णमासी अतिक्रान्ता, एवं खलु कथयति। व्याख्यातारं पुनः पश्यामः। पौर्णमास्याः उपरि कृष्णपक्षे कतिपय अहोरात्रैः व्यवधाने अपि सामीप्यम् अस्ति एव। नाम पौर्णमासी अतीता, अधुनैव पौर्णमासी अतीता, शुक्लपक्षस्य अन्तिमा तिथिः भवति खलु। ततः कानिचन कृष्णपक्षस्य दिनानि ऊर्ध्वं गतानि। तदा केनचन अयं प्रयोगः क्रियमाणः वर्तते। नाम या एषा पौर्णमासी अतिक्रान्ता तस्याम् अग्निना आधिता। नाम तस्यां तत्र अग्निना नाम अग्निद्वारा अथवा अग्नेः तत्र आधानं कृतवान्, अग्न्याधानं कृतवान् इति भावः। व्याख्याते पौर्णमास्यान्तरेण सजातीयेन व्यवधानाभावः। नाम प्रकृते कृष्णपक्षस्य केचन अहोरात्राः गताः वर्तन्ते, अतः तत्र अव्यवहितता एव ज्ञेया एतावता। कुतः? यतः इतोपि अन्यया कयाचित् पौर्णमास्या एतावता व्यवधानं न कृतं वर्तते, यत्र अयं प्रयोगः क्रियमाणः वर्तते। चिन्तयन्तु, काचित् पौर्णमासी गता, ततः अनन्तरं कृष्णपक्षस्य केषाञ्चन अहोरात्राणां पश्चात् इदम् उच्यमानं वर्तते, इदं वाक्यम् उच्यमानं वर्तते। तत्र सामीप्यं वर्तते एव, यतः तुल्यजातीयत्वेन, यतः या पौर्णमासी गता तादृशी एव पौर्णमासी पुनः एतावता नागता वर्तते। अतः अव्यवहितत्वमेव तत्र अवगन्तव्यम्। आम्, यदि एका पौर्णमासी गता, तदनन्तरं सर्वोपि कृष्णपक्षः गतः, तदनन्तरम् अपरापि पौर्णमासी गता, अपरस्याः पौर्णमास्याः अनन्तरं केषुचित् अहोरात्रेषु गतेषु एषा व्यवस्था न युज्येत। सम्यक्। अतः प्रकृते अनद्यतनभूते क्रियायाः सामीप्ये गम्यमाने लङ् न भवति, अपि तु लुङ् एव भवति। स च आधिता इति अस्ति। व्याख्याता कथयति, धा धातोर्लुङि नाम आङ् उपसर्गपूर्वकत्वात्, धा धातोर्लुङि स्थाघोरि चेति धा धातोः इत्वं सिचः कित्वं च, एषा प्रक्रिया सर्वापि पूर्वं पठिता वर्तते। ह्रस्वादङ्गादिति सिचो लोपः, एषा सर्वा प्रक्रिया पूर्वं पठिता अस्ति। अन्यदपि उदाहरणं कथयति, सोमेन अयष्ट, अग्निना आधिता नाम अग्निद्वारा आधानं कृतवान्, पुनश्च सोमेन अयष्ट, तत्रापि वाक्यं योजनीयम्, अनुषङ्गः भवति। तत्रापि कथयति व्याख्याता, येयं पौर्णमासी अतिक्रान्ता नाम गता तस्याम् इत्यनुषज्यते। नाम तस्यां सोमेन अयष्ट, सोमयागं कृतवान् इति भावः। एवं खलु इति क्रियासामीप्ये गम्ये लङः निषेधस्य न अनद्यतनवत् इति खलु।
अनद्यतनवद्भावः न भवति कदा क्रियाप्रबन्धसामीप्ययोः गम्यमानयोः इति सः मुख्यः विषयः बुद्धौ स्थापनीयः। समीचीनं। ततः अग्रे कथयति अथ क्रियासातत्ये लुटो निषेधमुदाहरति। क्रियासातत्ये वा अथवा क्रियासामीप्ये। क्रियासातत्ये तु पूर्वम् उदाहृतमेव खलु। किं यावज्जीवम् अन्नं अदादास्यति वा सामीप्यमुक्तं सामीप्य च येयं पौर्णमासी अतिक्रान्ता तस्याम् अग्नि आधिता अयष्टा इति लुङः विषयः उक्तः। इदानीं लृटि क्रिया सामीप्ये इत्येव स्यात् खलु। अतः क्रिया सातिथ्ये इति लुटमादाय यदुच्यमानो अस्ति तन्न युज्यते वा इति मम भाति। पश्यामः। येयं येयम् अमावस्या येयम् अमावास्या एवं व्याख्यात्रापि तथैव उच्यमानमस्ति। येयम् अमावस्या मूले पश्यन्तु। येयम् अमावस्या आगामिनी तस्याम् अग्निना आधास्यते। एवं खलु। अतः प्रकृते इदं सामीप्यस्य एव उदाहरणं वर्तते। सातत्यकथने प्रायः व्याख्याता भ्रान्तः इति भाति। यदि अहं स्यां भ्रान्तः तर्हि भवद्भिः परिष्करणीयम्। अस्तु। कथय येयम् अमावास्या मूले पश्यामः। येयम् अमावास्या आगामिनी तस्याम् अग्निना आधास्यते सोमेन यक्ष्यते। व्याख्याता कथयति येयम् अमावास्या आगामिनी तस्याम् इति अनुषज्यते। क्व सोमेन यक्ष्यते इत्यत्रापि सम्यक् इति विशेषः वर्तते। अत्रापि तद् सामीप्यमेव वर्तते। सामीप्यं तुल्यजातीयेन अव्यवधानम् इति उच्यते। येयम् अमावास्या आगामिनी या अमावास्या वर्तते ततः पूर्वं शुक्लपक्षस्य केचन अहोरात्राः सन्ति तदा इदमुच्यमानं वर्तते। नाम आगामिनी अमावास्या या वर्तते अमावास्या नैव या आगामिनी अमावास्या वर्तते ततः पूर्वं कृष्णपक्षस्य एव केचन अहोरात्राः वर्तन्ते। ततः पूर्वं तत्र कयाचिद् अन्यया अमावास्यया व्यवधानं न कृतं वर्तते। सामीप्यञ्च तुल्यजातीयेन अव्यवधानं अमावास्यया एव व्यवधानं नास्ति इति कृत्वा तत्र क्रियासामीप्यगम्यमाने अनद्यतनवद्भावः न भवति। नाम अनद्यतने लुड् यः विहितः सः न भवति। परन्तु प्रकृते लृट् लकारः एव प्रयुज्यते इति भावः। सम्यक् इति कश्चन विशेषः एतत् सूत्रगतः भवति। इदानीम् अस्माभिः अग्रिमं सूत्रमत्र पठनीयं वर्तते। व्याख्यातासूत्रं प्रति इङ्गितं करोति। भविष्यति मर्यादा मूले पश्यामश्चेत् भविष्यति मर्यादा वचने वरस्मिन् भविष्यति मर्यादा वचने वरस्मिन् इत्यस्ति। भविष्यति इति सप्तमी विभक्तेः एकवचनान्तं भवति। मर्यादा वचने इति सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। अवरस्मिन् इत्यपि सप्तम्यन्तमेव भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। अत्र मर्यादा उच्यते अनेन इति मर्यादा वचनम् एवं
उपपदसमासः द्रष्टव्यः। ततः प्रकृते क्रियाप्रबन्धसामीप्ययोः नानद्यतनवत् क्रियाप्रबन्धसामीप्ययोः इत्यतः न अनद्यतनवत् इति च अनुवर्तते। ततः धातोः प्रत्ययः परश्च इत्यादिकं सर्वमत्र सम्पद्यते। व्याख्याता कथयति अवरस्मिन् इति छेदः। तच्च अस्माभिः कृतः एव मर्यादावचने इति सप्तमी अवरस्मिन् इति अवर् इति सर्वनामशब्दस्य सप्तमीविभक्तेः एकवचनान्तञ्च भवति इति भावः। सम्यक्। ततः अग्रे कथयति अनद्यतनवन्नेति मूले सूत्रार्थः द्रष्टव्यः। भविष्यति काले मर्यादोक्तौ अवरस्मिन् प्रविभागे अनद्यतनवत् न इति। एवं खलु? नाम अवरस्मिन् प्रविभागमादाय मर्यादा यदि गम्यमाना भवति तदा भविष्यतः काले अनद्यतनवत् यः प्रत्ययः विहितः भवति, नाम अनद्यतनवत् भावः न भवति इति भावः। अनद्यतने यः प्रत्ययः विहितः भवति सः न भवति इति। परन्तु भविष्यतः कालः एव अत्र विवक्षितः वर्तते। अनद्यतनभूतः अत्र न विवक्षितः वर्तते। सूत्रे साक्षात् भविष्यति इत्येतस्य एव ग्रहणसामर्थ्यात्। पुनः सूत्रार्थमवधानेन पठामः। भविष्यति काले मर्यादोक्तौ अवरस्मिन् प्रविभागः अनद्यतनवत् न। उदाहरणे इतोपि स्फुटी भविष्यति विषयः। अपेक्षितं चेत् उदाहरणम् अवगत्य पुनः तत्र सूत्रार्थस्य एकवारं सङ्गतिः क्रियते यदि तर्हि अवशिष्टः संशयः अपि अपगतः भवति। सम्यक्। तत्र व्याख्याता कथयति लुट् नेत्यर्थः। अनद्यतनभविष्यति काले कः विधीयते? लुडेव खलु। अतः लुड् न भवति इति भावः। कथयति प्रबन्धार्थमिति भाष्यं। पूर्वं तु क्रियाप्रबन्धसामीप्य क्रियाप्रबन्धार्थे इत्युक्तं खलु। प्रकृते तु अक्रियाप्रबन्धार्थमिदम्। असामीप्यार्थं चेति कैयटः। कैयटस्तु उभयोः अपि निषेधं करोति अत्र। भाष्ये तावत् अक्रियाप्रबन्धार्थम् इत्युक्तं। परन्तु प्रकृते तु असामीप्यार्थं च चकारं नाम चकारयोजनेन अक्रियाप्रबन्धसामीप्यार्थम् इति कैयटस्य अभिमतं वर्तते। उदाहरणं योऽयमध्वा व्याख्याता इङ्गितं करोति योऽयमिति मूलं पश्यामश्चेत् योऽयमध्वा गन्तव्यः आपाटलिपुत्रात् तस्य अवरं कौशम्ब्यास्तत्र सक्तुं पास्यामः। योऽयमध्वा गन्तव्यः आपाटलिपुत्रात् तस्य यदवरं कौशम्ब्याः तत्र सक्तून् पास्यामः। तर्हि अत्र लृट्लकारः क्व दृश्यते? पास्यामः इत्यत्र दृश्यते। सम्यक् व्याख्याता बोधयति उदाहरणस्य अर्थं। कथयति कस्मिंश्चित् जनपदे वसतः पाटलिपुत्राख्यं नगरविशेषं जिगमिषोः। नाम कस्मिंश्चित् नगरे कश्चन वसति, सः इदानीं तस्मात् नगरात् पाटलिपुत्राख्यं नगरं प्रति गन्तुमिच्छति। तादृशजिगमिषोः इदं वाक्यं। सः एतद्वाक्यं कथयति किं? मूले पुनः पश्यन्तु। योऽयमध्वा गन्तव्यः आपाटलिपुत्रात् तस्य अवरं कौशाम्ब्याः तत्र सक्तून् पास्यामः। कथयति तस्य आपाटलिपुत्रात् योऽयं गन्तव्यः
अध्वा नाम आपाटलिपुत्रात् पूर्वं यः अत्र मार्गः मया गन्तव्यः वर्तते तस्य अध्वनः मध्यवर्तिन्याः कौशाम्ब्याः यदवरं पूर्वप्रदेशः कौशाम्ब्याः यद् अवरं पश्यन्तु तर्हि मूले कथम् अन्वयः कर्तव्यः वर्तते। योऽयमध्वा गन्तव्यः पाटलिपुत्रात् तस्य नाम तस्य अध्वनः मध्यवर्तिन्याः कौशाम्ब्याः यदवरम् अवरं नाम पूर्वप्रदेशः नाम कौशाम्ब्याः अपि पूर्वं यद् वर्तते तत्र सक्तून् श्वः प्रभृति पास्यामिति योजना। श्वः प्रभृति तत्र सक्तून् पास्यामः यतः अनद्यतनवत् न सः प्रत्ययः अत्र न भवति कः लुट् न भवति लृडेव भवति पास्यामः इत्येव भवति इति भावः। एवं खलु अग्रे कथयति अत्र कौशाम्ब्याः इति मर्यादा गम्यते अवरम् इत्यनेन अवरत्वं गम्यते। अत्र भविष्यत्यनद्यतने लुट् न किन्तु लृडेव इति भावः लृट् लकारः एव भवति इति अर्थः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रे सूत्रं भवति व्याख्याता इङ्गितं करोति कालविभागे मूले पश्यामः चेत् कालविभागे चानहोरात्राणाम् इदानीं गतसूत्रं सम्यक् बुद्धौ स्थापनीयं किं भविष्यति मर्यादावचने वरस्मिन् एवं खलु। ततः व्याख्याता कथयति पूर्वसूत्रमिति मूले कथयति पूर्वसूत्रं सर्वम् अनुवर्तते समग्रमपि भविष्यति मर्यादावचने वरस्मिन् इति समग्रमपि सूत्रमत्र अनुवर्तते। व्याख्याता कथयति अग्रे भविष्यति मर्यादावचने वरस्मिन् इति मर्यादावचने वरस्मिन् इति सूत्रम् इत्यर्थः। एवं खलु सूत्रे कालविभागे इति सप्तम्यन्तं पदं भवति च इति तु अव्ययपदं भवति। ततः अनहोरात्राणाम् इति च षष्ठ्यन्तं तृतीयान्तं पदं भवति। कालस्य विभागः कालविभागः तस्मिन् कालविभागे ततः अहानि च रात्रयश्च अहोरात्राः न अहोरात्राः अनहोरात्राः तेषाम् अनहोरात्राणाम् एवं खलु। इतरेतरयोगद्वन्द्वगर्भनयतत्पुरुषसमासः अत्र ज्ञेयः। सम्यक् पदच्छेदादिकं ज्ञातं किं किम् अनुवर्तते इति ज्ञातं धातोः प्रत्ययः परश्च इत्येते अधिकाराः अपि अत्र सन्ति एव। अतः इदानीं सूत्रार्थं प्रति गन्तव्यं वर्तते। व्याख्याता ततः पूर्वं किं कथयन् अस्ति इति पश्यामः। ननु कालमर्यादायामपि पूर्वसूत्रेणैव सिद्धम् इत्यतः आह अहोरात्रेति मूले पश्यन्तु अहोरात्रसम्बन्धीनि विभागे प्रतिषेधार्थमिदम् अनहोरात्राणाम् इति प्रतिषेधः विशेषेण उक्तः खलु। अतः प्रतिषेधार्थमेव वस्तुतः इदं सूत्रं वर्तते इति भावः। कथयति तथा च अहोरात्रसम्बन्धिनि प्रविभागविशेषे यथा यादृशः प्रविभागः पूर्वं दृष्टः किं नाम गन्तव्यः यः अयमध्वा गन्तव्यः पाटलिपुत्रात् तस्य अवरत्वं कौशाम्ब्याः तत्र सक्तून् पास्यामः। कौशाम्ब्याः पूर्वं यः तत्र क्षेत्रविशेषः अथवा पूर्वप्रदेशविशेषः तत्र वयं सक्तून् पास्यामः इति पूर्वं तत्र योजना क्रियमाणा वर्तते।
व्याख्याता कथयति तथा च अहोरात्रसम्बन्धिनि प्रविभागे भविष्यति मर्यादावचने इत्युक्तविधिर्न भवति इत्यर्थः। सम्यक् इति भावः। कथयति ननु भविष्यति मर्यादावचने वरस्मिन् कालविभागे चानहोरात्राणाम् इत्येकमेव सूत्रं कुतो न कुतः पृथक् सूत्रं कृतम् इत्यतः योगविभाग उत्तरार्थः। योगविभागः कृतः वर्तते तद् उत्तरार्थः नाम इतः अग्रिमसूत्रे तस्य प्रयोजनं वर्तते तदर्थं योगविभागः तदर्थं सूत्रद्वयं कृतमिति भावः। कथयति इदमुत्तरसूत्रे स्पष्टी भविष्यति परस्मिन् विभाषा इति यद् वर्तते तत्र अयं विषयः स्पष्टी भविष्यति इति भावः। अग्रे कथयति योऽयं वत्सर आगामि इति नाम उदाह्रियते मूले पश्यन्तु योऽयं वत्सर आगामि तस्य यदवरम् आग्रहायण्याः तत्र युक्ताः अध्येष्यामहे इति। एवं खलु इत्यस्ति परन्तु प्रकृते भविष्यतिकाले मर्यादोक्त अपरस्मिन् प्रविभागे न अनद्यतनवत् न भवति इत्युक्तं खलु। तर्हि अहोरात्रसम्बन्धिनि विभागे प्रतिषेधार्थम् इति उच्यमानं वर्तते। तर्हि कालमादाय मर्यादायाम् अपरप्रविभागः यदि वक्तव्यः भवति तर्हि अपि भविष्यत्काले धातोः अनद्यतनवत् प्रत्ययविधिः न भवति। एवं खलु यदि सः कालः मर्यादाविभागगत अहोरात्रसम्बद्धः न भवेत् इति खलु सूत्रस्य अर्थः। तर्हि योऽयं सत्यं योऽयं वत्सरः आगामि तस्य यदवरम् आग्रहायण्याः तत्र युक्ताः अध्येष्यामहे। यः अग्रिमः आगामी यः वत्सरः वर्तते तत्र या आग्रहायणी ततः पूर्वकालविशेषः तत्र युक्ताः तत्र मिलित्वा वयम् अध्ययनं करिष्यामः इति उदाहरणं भवति। वस्तुतः इति सत्यं। तर्हि प्रकृते वत्सरविशेषः गम्यमानः वर्तते। वस्तुतः प्रकृते अयं लिट् अपि च अनद्यतनवद्भावस्य निषेधस्तु गतसूत्रेणैव सिद्धः। अनहोरात्राणामिति कुतः उच्यमानं वर्तते तदिदानीम् अत्र दलकृत्य स्फुटी भविष्यति तत्र लुडेव भविष्यति तत्र गतसूत्रेण उक्तः निषेधः प्रवृत्तः न भविष्यति इति भावः। व्याख्याता कथयति कालतः मर्यादायाम् उदाहरणम् इदम् यद्यपि गतसूत्रेणैव सिद्धं परन्तु अस्य सूत्रस्य तु अनहोरात्राणामिति निषेधार्थं कथनम् इति अपि स्मर्तव्यम्। ततः पूर्वं व्याख्याता कथयति आग्रहायण्याः इति मार्गशीर्षपौर्णमास्याः इत्यर्थः। युक्ताः इति नियमयुक्ताः नियमयुक्ताः इति अर्थः अत्र स्वीकृतः वर्तते। अध्येष्यामहे कथयति अत्र न लुट् किन्तु लुडेव इति भावः। सम्यक्। इदानीम् अहोरात्रविषये अग्रे यदुच्यमानं वर्तते तत् पश्यामः। तत्र निषेधः उक्तः खलु न अहोरात्राणाम् इत्युक्तं खलु। कथयति 15 रात्र इति 15 यस्य मूले आदौ पठनीयम् अनहोरात्राणां किं योऽयं मासः आगामी तत्र यः अवरः 15 रात्रः तत्र अध्येता स्महे। अत्र अनद्यतनवद्भावस्य भविष्यति निषेधः न जातः अतः लुडेव प्रवृत्तः। अनद्यतनवद्भावगम्यस्य लुटः निषेधः न जातः अतः लुडेव प्रवृत्तः। तत्र व्याख्याता कथयति 15 रात्रयः यस्य पक्षस्य इति बहुव्रीहिः अच प्रत्यन्वपूर्वात् इति अजिति योगविभागात् अच समासान्तः क्व 15 रात्र इत्यत्र कथयति
यद्वा पञ्चदशानां रात्रिणां समाहारः पञ्चदशरात्रः अहः सर्वैकदेशसङ्ख्यातपुण्याचरात्रः इति अच्प्रत्ययान्तः सङ्ख्यापूर्वं रात्रं क्लीबमिति तु लिङ्गम् अशिष्यं लोकाश्रयत्वात् लिङ्गस्य इति वचनान्न भवति। नाम लिङ्गं तु अशिष्यं भवति भोः, लोकात् लिङ्गं गृह्यते, अतः सङ्ख्यापूर्वं रात्रं क्लीबम् अत्र पञ्चरात्र इत्यादिषु न प्रवर्तते। नाम लोके तथा व्यवहारः इति कारणात् पञ्चदशरात्रः इति। सम्यक्। अतः प्रकृते लुडेव भवति, लृट् न भवति। एतदर्थमेव वस्तुतः इदं सूत्रं। तथापि एकसूत्रं न कृतमिति चेत् तत्र उक्तमेव उत्तरार्थः योगविभागः एषः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भवामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च लकारार्थप्रकरणस्यास्य अस्माकं क्रमे एष चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।